नमस्ते प्रिय प्रेक्षकाः। अत्र श्रीमदा वेदव्यासेन विरचितायाः श्रीमद्भगवद्गीतायाः कर्मसन्न्यासयोगमिति पञ्चम अध्यायात् समुद्धृतः पञ्चमः श्लोकः अहमत्र पठामि। यस्साङ्ख्यै प्राप्यते स्थानं तद् योगैरभिगम्यते एकं साङ्ख्यं च योगं च य पश्यति स पश्यति। अथ श्लोकस्य पदच्छेदः। यद् साङ्ख्यैः प्राप्यते स्थानं तद् योगैरपि गम्यते एकं साङ्ख्यं च योगं च यः पश्यति सः पश्यति। अनन्तरं श्लोकस्य अन्वयः। साङ्ख्यैः यद् स्थानं प्राप्यते तद् योगैः अपि गम्यते एकं साङ्ख्यं योगं च यः पश्यति सः पश्यति। अन्ते श्लोकस्य सारांशश्च। कर्मसन्न्यासिनः यादृशं स्थानं प्राप्यते कर्मयोगिनः अपि तादृशं स्थानं गम्यते। कर्मसन्न्यासं कर्मयोगं च एकदारूपेण दृश्यमानः योगी परमार्थं पश्यति इति श्लोकस्य सारांशः। धन्यवादः।